तेजो वदिष्ये यशो वदिष्ये उदयनं तमो वदिष्ये विश्वभूतानि सृष्टोमृषयातिनः देव्यो नमस्तनेलग्रेवाय सह नमो सुभद्भ्यो रक्तञ्जलभ्यः प्रकुन्दानां पतये नमो नमो विष्णेशलिङ्गिरिचराय कुलदेभ्यश्च वो नमो नमः उगणाभ्यश्च गोहतेभ्यश्च वो नमो नमः कृत्सेभ्यो कृत्सपदेभ्यश्च वो नमो नमः व्रातेभ्यो व्रातपदेभ्यश्च वो नमो नमः विश्वं पष्टङ्ग्रामे अस्कलनाथुरो द्रोतनामयस्वरक्षयद्वीराय नमसा विधे अविष्मन्तो नमसा विधेमते आरात्ते गोब्धवतमोर्षक्ते क्षयद्वीराय सुम्नमस्मेते अस्तु रक्षाचनाधिचदेव बृह्यधाचन शत्रुविनश्च मे यन्ताच मे भर्ताच मे क्षेमश्च मे धृतश्च मे विश्वश्च मे महश्च मे सद्विच्छाश्च मे वसुराश्च मे प्रियकरश्च मे नमश्च मे श्यामाकाश्च मे परिवाराश्च मे पितरो न वदन्तु ॐ शान्तिः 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 भद्रं कर्णे विशृणुयाम देवाः भूतं वदिष्ये भवनं वदिष्ये